अथाष्टपञ्चाशः सर्गः। इत्युक्तः करुणम् वाक्यम् वानरैस्त्यक्तजीवितैः स बाष्पो वानरान् गृध्रः प्रत्युवाच महास्वनः। यवीयान् सममभ्राता जटायुर्नाम वानराः यमाख्यातः तम् युद्धे रावणेन बलीयसा वृद्धभावादपक्षत्वात् शृण्वंस्तदपि मर्षये न हि मे शक्तिरस्त्यद्य भ्रातुर्वैरविमोक्षणे पुरा वृत्रवधे वृत्ते स चाहम् च जयैषिणौ आदित्यमुपयातौ स्वोज्ज्वलन्तम् रश्मिमालिनम् आवृत्याकाशमार्गेण जवेन स्वर्गतौ भृशम् मध्यम् प्राप्ते तु सूर्ये तु जटायुरवसीदति तमहम् भ्रातरम् दृष्ट्वा सूर्यरश्मिभिरर्दितम् पक्षाभ्याम् छादयामास स्नेहात् परमविह्वलम् निर्दग्धपत्रः पतितो विन्ध्येऽहम् वानरर्षभाः अहमस्मिन् वसन् भ्रातुः प्रवृत्तिम् नोपलक्षये जटायुषस्त्वेव मुक्तो भ्रात्रा सम्पातिना तदा युवराजो महाप्रज्ञः प्रत्युवाचाङ्गदस्तदा जटायुषो यदि भ्राता श्रुतम् ते गदितम् मया आख्याहि यदि जानासि निलयम् तस्य रक्षसः अदीर्घदर्शनम् तम् वै रावणम् राक्षसाधमम् अन्तिके यदि वा दूरे यदि जानासि शंसनः ततो ब्रवीन्महातेजा भ्राता ज्येष्ठो जटायुषः आत्मानुरूपम् वचनम् वानरान् सम्प्रहर्षयन् निर्दग्धपक्षो गृध्रोऽहम् गतवीर्यः प्लवङ्गमाः वाङ्मात्रेण तु रामस्य करिष्ये साह्यमुत्तमम् जानामि वारुणान् लोकान् विष्णोस्त्रैविक्रमानपि देवासुरविमर्दांश्च ह्यमृतस्य विमन्थनम् रामस्य यदिदम् कार्यम् कर्तव्यम् प्रथमम् मया जरया च हृतम् तेजः प्राणाश्च शिथिला मम तरुणीरूपसम्पन्ना सर्वाभरणभूषिता ह्रियमाणा मया दृष्टा रावणेन दुरात्मना क्रोशन्ती राम रामेति लक्ष्मणेति च भामिनी भूषणान्यपविध्यन्ती गात्राणि च विधुन्वती सूर्यप्रभेव शैलाग्रे तस्याः कौशेयमुत्तमम् असिते राक्षसे भाति यथा वातडिदम्बुदे ताम् तु सीतामहम् मन्ये रामस्य परिकीर्तनात् श्रूयताम् मे कथयतो निलयम् तस्य रक्षसः पुत्रो विश्रवसः साक्षात् भ्राता वैश्रवणस्य च अध्यास्ते नगरीम् लङ्काम् रावणो नाम राक्षसः इतो द्वीपे समुद्रस्य सम्पूर्णे शतयोजने तस्मिन् लङ्कापुरी रम्या निर्मिता विश्वकर्मणा जाम्बूनदमयैर्द्वारैश्चित्रैः काञ्चनवेदिकैः प्रासादैर्हेमवर्णैश्च महद्भिः सुसमाकृता प्राकारेणार्कवर्णेन महता च समन्विता तस्याम् वसति वैदेही दीना कौशेयवासिनी रावणान्तःपुरे रुद्धा राक्षसीभिः सुरक्षिता जनकस्यात्मजाम् राज्ञस्तस्याम् द्रक्ष्यथ मैथिलीम् लङ्कायामथ गुप्तायाम् सागरेण समन्ततः सम्प्राप्य सागरस्यान्तम् सम्पूर्णम् शतयोजनम् आसाद्य दक्षिणम् तीरम् ततो द्रक्ष्यथ रावणम् तत्रैव त्वरिताः क्षिप्रम् विक्रमध्वम् प्लवङ्गमाः ज्ञानेन खलु पश्यामि दृष्ट्वा प्रत्यागमिष्यथ आद्यः पन्थाः कुलिङ्गानाम् ये चान्ये धान्यजीविनः द्वितीयो बलिभोजानाम् ये च वृक्षफलाशनाः भासास्तृतीयम् गच्छन्ति क्रौञ्चाश्च कुररैः सह श्येनाश्चतुर्थम् गच्छन्ति गृध्रा गच्छन्ति पञ्चमम् बलवीर्योपपन्नानाम् रूपयौवनशालिनाम् षष्ठस्तु पन्था हंसानाम् वैनतेयगतिः परा वैनतेयाच्च नो जन्म सर्वेषाम् वानरर्षभाः गर्हितम् तु कृतम् कर्म येन स्म पिशिताशिनः
प्रतिकार्यम् च मे तस्य वैरम् भ्रातृकृतम् भवेत् इह स्थोऽहम् प्रपश्यामि रावणम् जानकीम् तथा अस्माकमपि सौपर्णम् दिव्यम् चक्षुर्बलम् तथा तस्मादाहारवीर्येण निसर्गेण च वानराः आयोजनशतात् साग्राद्वयम् पश्याम नित्यशः अस्माकम् विहिता वृत्तिर्निसर्गेण च दूरतः विहिता वृक्षमूले तु वृत्तिश्चरणयोधिना उपायो दृश्यताम् कश्चिल्लङ्घने लवणाम्भसः अभिगम्य तु वैदेहीम् समर्थार्थागमिष्यथ समुद्रम् नेतुमिच्छामि भवद्भिर्वरुणालयम् प्रदास्याम्युदकम् भ्रातुः स्वर्गतस्य महात्मनः ततो नीत्वा तु तम् देशम् तीरे नदनदीपतेः निर्दग्धपक्षम् सम्पातिम् वानराः सुमहौजसः तम् पुनः प्रापयित्वा च तम् देशम् पतगेश्वरम् बभूवुर्वानरा हृष्टाः प्रवृत्तिमुपलभ्यते इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 58 सर्गः।